रङ्गैस्तुष्टवागुंसस्तनूभिः व्यसेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्ति। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। हृदं वच्मि, सत्यं वच्मि, अवक्तं माम्, अववक्तारम्, अवश्रोतारम्, अवधातारम्, अवधातारम्, अवानूजानमवशिष्यम्, अवपश्चातात्, अवपुरस्तात्, अवोत्तरातात्, अवदक्षिणातात्, अवचोर्ध्वातात्, अवाधरातात्, सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वो जायते, सर्वं जगदिदं तत्त्वो तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वम् अवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो। गणादीन् पूर्वमुच्चाङ्गवर्णादींस्तदनन्तरम् अनुस्वारपरतरः अर्धेन्दुरचितं तारेण रुद्धम् एतत्तव मनुष्यरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान्त्यरूपम् बिन्दुरुत्तररूपम् नादसंहारम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निजगायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रजं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्राङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये। गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये एतदर्वशिरसयोधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र गुणमेधते स पञ्चमहापापात् प्रमुच्यते। सायमधीयानो दिवसकृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति। सायं प्रातः प्रयुञ्जानो अपाको भवति सर्वात्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदमधर्वशीर्षमशीर्षाय न ध्येयं यो यदि महादास्यति स पापीयान् भवति। सहस्रावर्तनादय्यं काममधीते तं दमनेन साधयेत्। अनेन गणपतिर्मभिकिञ्चति स वाग्निर्भवति। चतुर्थ्यामनस्तं जपति स विद्यावान् भवति। इति अधर्वणवाक्यं ब्रह्माद्यावरणं विद्या न बिभेति कदाचनेति। यो दुर्वाङ्कुरैर्जयति स वै श्रवणोपमो भवति। यो लाभ्यैर्जयति स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण जयति स वाञ्छितफलमवाप्नोति। यसाज्यसमितिर्जयति स सर्वं लभते स सर्वं लभते। अष्टो ब्रह्मणा सम्विग्राहित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्या प्रतिमा सन्निधौ वायत्वा।